श्री गणेशाय नमः। ॐ श्री भगवत्ये नमः। अथ श्री दशमहाविद्यास्तोत्रपाठः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी, नमस्ते कालिके काल महाभयविनाशिनी, शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे, प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं, जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं, करालां विकटां घोरां मुण्डमाला विभूषितां, हरार्चितां हराराध्यां नमामि हरवल्लभां, गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां, हरिप्रियां महामायां नमामि ब्रह्मपूजितां, सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां, मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां, प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं, उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां, नीलां नीलघनश्यामां नमामि नीलसुन्दरीं, श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां, प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं, विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं, आद्यामाद्या गुरोराद्यां आद्यानाथ प्रपूजितां, श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं, प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां, त्रिपुरासुन्दरी बालां अबलागणभूषितां, शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं, सुन्दरीं तारिणीं सर्व शिवागणविभूषितां, नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां, सर्वसिद्धिप्रदां नित्यां अनित्यां गणवर्जितां, सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां, विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं, महेशभक्तां माहेशीं महाकालप्रपूजितां, प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं, रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं, भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं, चतुर्भुजां दशभुजां अष्टादशभुजां शुभां, त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां, अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं, कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं, षोडशीं विजयां भीमां धूम्रां च बगलामुखीं, सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं, प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी, नमस्ते कालिके काल महाभयविनाशिनी, शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे, प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं, जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं, करालां विकटां घोरां मुण्डमाला विभूषितां, हरार्चितां हराराध्यां नमामि हरवल्लभां, गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां, हरिप्रियां महामायां नमामि ब्रह्मपूजितां, सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां, मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां, प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं, उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां, नीलां नीलघनश्यामां नमामि नीलसुन्दरीं, श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां, प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं, विश्वेश्वरीं महाघोरां
महाघोरां विकटां घोरनादिनीम् आद्यामाद्या गुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्या गुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास
प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्या गुरोराद्याम् आद्यानाथप्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां
प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्या गुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्या गुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं
भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्षा जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरी सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णाविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्या गुरोराद्याम् आद्यानाथप्रपूजितां श्रीदुर्गां धनदामत्र पूर्णां पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां अनित्यां गणवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिं प्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। ॐ श्रीभगवत्यै नमः इति 10 महाविद्यास्तोत्रम्।